श्रीशैलेहदया पात्रं देवज्ञातगुणानवमिति नृपरोणं वन्दे रम्यजा मातरं मुनिं लक्ष्मीनाथसमारम्भां नादयामनमध्यमामस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां योनिचमच्युतपदां भोजयुग्मरक्माव्यामोहतस्रान्तुणियामेने अस्मद्गुरोपगतो सदैकसिन्धौ रामानुजचरणौ शरणं प्रपद्ये। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। गुरुब्रह्मा गुरुविष्णु गुरुदेव महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। व्यासा विष्णुरूपा व्यासरूपा विष्णवे नमो वै ब्रह्मणे वासिष्ठाय नमो नमः। आचमनीं कृत्वा ॐ आचम्यां केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः। ओं श्रीकेशवाय नमः नारायण माधवाय नमः गोविन्दाय विष्णवे नमः। ओं मधुसूदनं त्रिविक्रमाय वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः। ओं पद्मनाभाय दामोदर नरसिंहाय नमः। ओं वासुदेव नरसिंहाय नमः। ओं अच्युताय नमः जनार्दनाय उपेन्द्राय हरे श्रीकृष्ण परब्रह्मणे नमः। उत्तिष्ठन्तो पद्मसाचाः येते भूम्बारकाः येते श्यां विरोधन ब्रह्मकर्मसमारभे प्राणायामं विनियोगः भूः। ओं भवः ओं स्वः ओं महः ओं जनः ओं तपगों सत्यं तत्सवतरवरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओं मा भोज्योतिरसोऽमृतं ब्रह्म भूर्भुवत्सवरो मम उपतदुर्तिक्षद्वारा श्रीपरमेश्वर चतुं शुभे शोभन मुहूर्ते श्री महाविष्णुरज्ञावरुद्धमान सज्जब्रूणादिद्वीपराधे श्वेतवराह कल्पे वैवस्वतवनुतरे कल्पृतं पादे जम्बुद्वीपे भारतवर्षभरतखण्ड मेरो दक्षिण दिग्भागे श्रीशैल ईशान्यप्रदेशे गंगा गोदावरी मध्यदेशे श्री गोदारंगनाथ गोकुल सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री क्रोधिनाम संवत्सरे दक्षिणायने वर्ष ऋतु श्रावणमासे कृष्णपक्षे अष्टम्यां सौम्यवासरे शुभनक्षत्रे सुवर्णशुभयोगे एवं गुणविशेषण विशिष्टायां श्रीमान् श्री भारद्वाजगोत्रस्य अखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीकृष्णपरब्रह्मदेवताभ्यो नमः। भक्तानां गोत्रनामः यजमानस्य श्रीमान् श्री बदनकुलगोत्रस्य सच्चिन्नारायण धर्मती समेतस्य आरतीनां देशस्य श्रीजानां देशवरलक्ष्मीनां सह कुटुम्बस्य नागलगोत्रस्य सत्यप्रभाकराणां देश पार्वतीनां देश वेङ्कटसूर्यप्रवीणकुमाराणां देशस्य यामिनी प्रियाङ्कानां देशः कुटुम्बस्य पशुपणेलगोत्रस्य वेङ्कटरमणानां देशस्य श्यामलतानां देशस्य मधुवनितानां देशस्य सायिनाग यशवन्तनां देशस्य सह कुटुम्ब काश्यपस्य सुब्बाराणां सह कुटुम्बस्य ताबेलगोत्रस्य श्रीनिवासनां देशस्य सीतारत्नानां देशस्य सूर्यानां देशस्य ज्योतिर्मयीनां देशस्य दर्शितकृष्णानां देशः कुटुम्बस्य श्रीवत्सगोत्रस्य लक्ष्मणरावनां देशस्य कृष्णवेण्यानां देशस्य श्रीहर्षनां देशस्य श्रीचन्द्रानां देशः कुटुम्बस्य नागलगोत्रस्य आञ्जनेयस्वामिनां देशस्य वीरविजयराणां देशस्य शङ्करनां देशः कुटुम्बस्य नागलगोत्रस्य वीरबाबुनां देशस्य जयश्रीनां देशस्य नागलगोत्रस्य सूर्यबाबुनां देशस्य हेमानां देशस्य नरेशनां देशस्य पावनीनां देशस्य विनोदनां देशस्य लक्ष्मीनां देशस्य सह कुटुम्बस्य पैटपालगोत्रस्य त्रिनाथरावनां देशः कृष्णाञ्जलीनां देशस्य मौनिकानां देशस्य नव्यश्रीनां देशस्य उमेशचन्द्रनां सह कुटुम्बस्य नागलगोत्रस्य रामबाबुनां देशस्य श्रीलक्ष्मीनां देशस्य वीरवेङ्कटनां देशस्य सत्यविजयनां देशस्य सत्यनारायणां सह नागलगोत्रस्य रामचन्द्रनां देशस्य वेङ्कटरमणवनां देशस्य हरिशंकरनां देशस्य श्रावणी दुर्गानां देशस्य सह कुटुम्बस्य पैडपालगोत्रस्य अम्बलराजनां देशस्य धर्मती समेतस्य रमणमनां देशः कुटुम्बस्य क्षेमस्थैर्य धैर्य विजय अभय आयुरायुराज्यं धर्मादिकं विमोक्ष कलशसुमुखे विष्णुकण्ठे रुद्रसमाश्रिता मूले तत्र स्थित ब्रह्ममध्ये मातृगणासुरत कुक्षौतु सागर सर्वे सप्तद्वीप वसुन्धरा ऋग्वेद यजुर्वेद सामवेद अथर्वणङ्गे सतासुर कलशाम्ब समाश्रिता ओं गंगे जमुने जय गोदावरी आत्माना पूजा द्रव्याणि च सम्प्रोक्ष्य पत्रपवित्र वा सर्वाव संगदोपव स्मरेत् पंडरेकाक्ष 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 शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसुदर्शं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगरिध्यानगम्यं वन्दे विष्णुभववीरं सर्वलोकैकनाथं एकस्यामपेतकोशेवं श्रीवत्साङ्गोस्तपद्भासिताङ्गं पुण्यापेदं पंडरेकाक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकीटकुण्डलसवेतवसरसरशिरेक्षण सहारवक्षस्थलसुभगौस्तुभं नमामि विष्णुधृताधर पद्मासन पद्मकर सर्वलोकैकपूजिते नारायण प्रिय दिव्य सुप्रिय सर्वदा ध्यायामि ध्यानं समर्पयामि पुरुषः सहस्राक्ष सहस्रवसभूभिं विश्वतो ऋत्वा अच्छतिष्ठदशाङ्गलं हिरण्यवर्णां हरिणीं सुवर्णसृजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह श्रीमते नवाहयामि आवाहयामि आवाहन समर्पयामि पुरुषये वेदकं सर्वं यद्भूत यच्च भव्यं समर्पयामि तस्मात् विराजपूरुषः प्रजनविजः देवा यज्ञमतन्वता वसन्तो अस्या शीताद्यं ग्रीष्म शुद्धोदक
स्नानं समर्पयामि स्नापयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि पंडानि समर्पयामि तं यज्ञं वर्षिभोक्षं वृषं जातमग्रदः तेन देवा अहिजन्तः साध्या ऋषश्चये यज्ञोपेतो वरयज्ञोपेतार्थं पुष्पं समर्पयामि स्फरेकं सर्वभूतानां तामिहोपह्वे दिव्यश्री चन्दनं समर्पयामि कृष्णाय नमः पादौ पूजयामि ओं श्रीकृष्ण देवताभ्यो नमः जामिनी पूजयामि ओं श्रीकृष्ण देवताभ्यो नमः ऊरुन् पूजयामि तुलसीदलानि पूजयामि ओं श्रीकृष्णाय नमः ओं कमलानादाय नमो वासुदेवाय नमः ओं सनातनाय नमः दयानिधये नमः ओं सर्वतीर्थकात्माय नमः ओं सर्वग्रहरूपिणे नमः ओं परात्पराय नमः श्रीकृष्णाष्टोत्तरशतनां पूजां समर्पयामि धूपमाग्रापयामि धूपानन्तरं साक्षात् दीपं दर्शयामि नैवेद्यं